ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अथ द्वाविंशोऽध्यायः। उद्धव उवाच कति तत्त्वानि विश्वेशा संख्यातानि ऋषिभिः प्रभो। नवैकादश पञ्चत्रीण्यात्तत्वमिह शुश्रुमा। केचित् षड्विंशतिं प्राहुरपरे पञ्चविंशति। सप्तैके नवषट्के चत्वार्येकादशा परे। केचित् सप्तदश प्राह षोडशैके त्रयोदश। एतावत्त्वं हि संख्यानां ऋषय यदविवक्षया। गायन्ति पृथगायुषमन्निदं नो वक्तुमर्हसि। श्रीभगवानुवाच युक्तं च सन्ति सर्वत्र भाषन्ते ब्राह्मणा यथा। मायां मदीयामुद्गृह्य वदतां किं नु दुर्घटा। नैतदेवं यथार्थत्वं यदहं वच्मि तत्तथा। एवं विवदतां हेतुं शक्तयो मे दुरत्यया। यासां व्यतिकरादासीद् विकल्पो वदतां पदा। प्राप्ते समदमेप्येते वादस्तमनुशाम्यति। परस्परानुप्रवेशात् तत्त्वानां पुरुषर्षभा। पौर्वापर्या प्रसंख्यानं यथा वक्तुर्विवक्षिता। एकस्मिन्नपि दृश्यन्ते प्रविष्टानीतराणि च। पूर्वस्मिन् वा परस्मिन् वा तत्त्वे तत्त्वानि सर्वशः। पौर्वापर्यमतो मीशां प्रसंख्यानमभीप्सता। यथा विविक्तं यदवक्त्रं गृह्णीमो युक्तिसम्भवात्। अनाद्यविद्या युक्तस्य पुरुषस्यात्मवेदना। स्वतो न सम्भवादन्यत् तत्त्वज्ञो ज्ञानदो भवेत्। पुरुषेश्वरयोरत्र न वैलक्षण्यमण्वपि।
तदन्यकल्पना पार्था ज्ञानं च प्रकृतिर्गुणः प्रकृतिर्गुणसाम्यं वै प्रकृतिरनात्मनो गुणाः सत्वं रजस्तम इति स्थित्युत्पद्यन्त हि तवः सत्वं ज्ञानं रजः कर्म तमो ज्ञानमिहोच्यते गुणव्यतिकरः कालः स्वभावः सूत्रमेव च पुरुषः प्रकृतिर्व्यक्तमहङ्कारो नभो नीलः ज्योतिरापाचितिरिति तत्त्वान्युक्तानि मे नव श्रोत्रं त्वग्दर्शनं घ्राणो जिह्वेति ज्ञानशक्तयः वाक्पाण्युपस्थपाय वङ्घ्रीकर्माण्यङ्गुभयं मनः शब्दस्पर्शो रसो गन्धो रूपं चेत्यर्थजातयः गत्युत्युत्सर्गशिल्पानि कर्मायतनसिद्धयः सर्गादो प्रकृतिर्यस्या कार्यकारणरूपिणी सत्त्वादिभिर्गुणैर्धत्ते पुरुषो व्यक्त हि ईक्षते व्यक्तादयो विकुर्वाणा धातवः पुरुषेक्षया लब्धवीर्याश्रयन्त्यण्डं संहता प्रकृतिर्बलात् सप्तैव धातव इति तत्रार्था पञ्चखादयः ज्ञानमात्मा भयाधार ततो देहेन्द्रियासवः षडित्यत्रापि भूतानि पञ्चषष्ठः परः पुमान् तैर्युक्त आत्मसम्भूतैः सृष्टवेदं समुपाविशत् चत्वार्ये वेति तत्रापि तेज आपोन्नमात्मनः जातानि तैरिदं जातं जन्मावयविनः खलु संख्याने सप्तदशके भूतमात्रेन्द्रियाणि च पंच पंचैकमनसा आत्मा सप्तदश स्मृतः तद्वत् षोडश संख्याने आत्मैव मन उच्यते भूतेन्द्रियाणि पंचैव मन आत्मा त्रयोदश एकादशत्वात्मासौ महाभूतेन्द्रियाणि च अष्ट प्रकृतयश्चैव पुरुषश्च न
न वेत्यथा अष्टौ प्रकृतयश्चैव पुरुषश्च न वेद्यत इति नाना प्रसंख्यानं तत्त्वानां ऋषिभिः कृता नाना प्रसंख्यानां तत्त्वानां विकृता सर्वं न्याय्यं युक्तिमत्वाद् विदुषां किम शोभना सर्वज्ञानयुक्तिमतवाद् विदुषां किं शोभनम् उद्धव उवाच प्रकृति पुरुषश्चोभ यद्यप्यात्मविलक्षणौ अन्योन्यापाश्रयात् कृष्णा दृश्यते नाभिधातयो प्रकृतौ लक्ष्यते यात्मा प्रकृतिश्च तथात्मनि एवं मे पुण्डरीकाक्ष महान्तं संशयं हृदि छेत्तुमर्हसि सर्वज्ञा वचोभिर्नयनैः पुनैः त्वत्तो ज्ञानमहि जीवानां प्रमोषस्ते त्रशक्तितः त्वमेव यात्ममायाया गतिं वेत्थ न चापरः श्रीभगवानुवाच प्रकृति पुरुषश्चेति विकल्पा पुरुषर्षभा एष वैकारिकः सर्गगुणव्यतिकरात्मकः ममाङ्गमाया गुणमयी अनेकधा विकल्पबुद्धिश्च गुणैर्विधत्ते वैकारिका त्रिविधो यात्ममेकामथाधिदैवामथिभूतमन्या दृग्रूपमार्गं वपुरात्र रन्ध्रे परस्परं सिद्ध्यति या स्वतः खे आत्मा यद्देशामपरो य आद्या स्वयानुभूत्याखिल सिद्धसिद्धिः एवं त्वगादिश्रवणादिचक्षुर्जिह्वादिनासादि च चेतयुक्ता योऽसौ गुणक्षोभकृतो विकारा प्रधानमूलान् महतः प्रसूतः अहं त्रिविन्मोहविकल्पहेतुरवैकारिकस्तामस ऐन्द्रियश्च आत्मा परिज्ञानमयो विवादो यस्तीति नास्तीति विदार्थनिष्ठः व्यर्थोऽपि नैवो परमेत पुंसां मत्तः परावृत धियां स्वलोकात् उद्धव उवाच तत्ता परावृत्य धिया स्वकृतैः कर्मभिः प्रभो उच्चावचान् यथा देहान् गृह्णन्ति विसृजन्ति च
तन्ममाख्या हि गोविन्द दुर्विभाव्यामनात्मभिः नाये तत् प्रायसो लोके विद्वांसः सन्ति वञ्चिताः श्रीभगवानुवाच मनः कर्ममयं नृणामिन्द्रियै पञ्चभिर्युता लोकालोकां प्रयातयन्या आत्मा तदनुवर्तते ध्यायन्मनोन विषयान् दृष्टान् वानुश्रुतानथा उद्यसीदत् कर्म तन्तं स्मृतिस्तदनुशाम्यति विषयाभिनिवेशेनात्मानं यस्मरेत् पुनः जन्तोर्वै कस्यचित् हेतोर्मृत्युरत्यन्तविस्मृतिः जन्मत्वात्मतया पुंसा सर्वभावेन भूरिदा विषया स्वीकृतिं प्राहुर्यथा स्वप्नमनोरथः स्वप्नं मनोरथं चेत्थं प्राक्तनं न स्मरत्यसौ तत्र पूर्वमिवात्मानमपूर्वं चानुपश्यति इन्द्रियाय न सृष्ट्येदं त्रैविध्यं भाति वस्तुनि बहिरन्तर्भिदा हेतुर्जनो सज्जनकृद् यथा नित्यदायङ्गभूतानि भवन्ति न भवन्ति च कालेन लक्ष्यवेगेन सूक्ष्मत्वात् तन्न दृश्यते यथा चिशां स्रोतसां च फलानां वा वनस्पते तथैव सर्वभूतानां वयोवस्थादयः कृताः सोऽयं दीपोर्चिषां यद्वश्रुतसां यतदिदं जलम् सोऽयं पुमानिति नृणां मृषा गीर्धीर्मृषायुषा मा स्वस्य कर्म बीजेन जायते सोऽप्ययं पुमान् म्रियते वा मरो भ्रान्त्या यथाग्निर्दारुसंयुतः निषेकगर्भजन्मानि बाल्यकौमारयौवना वयो मध्यं जरा मृत्योरित्यवस्थास्तयोर्नवा एता मनोरथमयीर्यन्यस्योच्चावचस्तनो गुणसङ्गादुपादत्ते क्वचित् कश्चिज्जहाति च आत्मना
पितृपुत्राभ्यामनुमेयौ भवाप्ययौ न भवाप्ययवस्तूनामभिज्ञोद्वयलक्षणः तयोतरोर्बीजाविपाकाभ्यां यो विद्वान् जन्मसंयमौ तरोर्विलक्षणो दृष्टा एवं दृष्टा तनो विकृतिरेवमात्माना मा विविच्या बुधा पुमान् तत्त्वेन स्पर्श सम्मूढा संसारं प्रतिपद्यते सत्त्वसङ्गादृशेन देवान् रजसा सुरमानुषान् तमसा भूततिर्यक्त्वा भ्रामितो याति कर्मभिः नित्यतो गायतः पश्चान्यथैवानुकरोति तान् एवं बुद्धिगुणान् पश्चान्निहप्यनुकार्यते यथाम्बसा प्रचलता तरवोऽपि चला इव चक्षुषा भ्राम्यमाणेन दृश्यते भ्रमतीव भो यथा मनोरथधिया विषयानुभवो मृषा स्वप्नदृष्टाश्च दासारः तथा संसार आत्मनः अर्थेय विद्यमानेऽपि संसृतिर्नानिवर्तते ध्यायतो विषयानस्य स्वप्ने नरथागमो यथा समादुद्धवमा भुङ्क्ष्वा विषया न सदिन्द्रियैः आत्मा ग्रहण निर्भातं पश्य वैकल्पिकं भ्रम क्षिप्तो वमानितो सद्भिः प्रलब्धो सूयितोऽथवा ताडिता सन्निबद्धो वा वृत्त्या वा परिहापितः निष्ठितो मूर्त्रितो वा ज्ञैर्बहुधैवं प्रकम्पितः श्रेयस्कामः कृच्छ्रगता आत्मनात्मानमुद्धरेत् उद्धव उवाच यथैव मनुबुद्ध्येयं वदनो वदतां वर सुदुस्सहमिमं मन्ये आत्मन्या सदतिक्रम विदुषामपि विश्वात्मन प्रकृतिर्हि बलीयसी ऋते त्वद्धर्मनिरतान् शान्तांस्ते चरणालयान् स्वस्ति श्री
श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे द्वाविंशोऽध्यायः। स्वस्ति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे द्वाविंशोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणताक्लेशनाशाय गोविन्दाय नमो नमः। बोलिए भागवत भगवान की जय।